हरिः ॐ पवमानस्सुवर्जनः पवित्रेण विचर्षणिः यपोतादपुनातुमाः पुनन्तु मा देवजनाः मुनन्तु मनवो धिया मुनन्तु विश्वायवः जातवेदसः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीध्यत् अग्ने कृत्वा क्रतो रनो यत्ते पवित्रमर्चिषिः अग्ने विततमन्तरा ब्रह्म तेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनती देव्यागात् यस्यै भग्यैस्तनुवो वेतपृष्ठाः दयामदन्तः सदमाध्येषु वयं श्यामपतयोरयीनाम् वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भोः द्या वा पृथिवी पयसा वयोभिः ऋतावरीयज्ञियो मा पुनीताम् बृहद्भिः सवितस्त्रुभिः वर्षिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहिमायेन देवाः पुनतः यो नापो दिव्यं कचः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे इह पावमानीरध्येति ऋषिभिः संवृतगं मृतं सर्वं स भूतमुष्णाति स्वदितं नोदरिश्वनाः पावमानीर्यो अध्येति ऋषिभिः संवृतं रसं तस्मै सरस्वती दुहे क्षीरकम् सर्पैर्मधोदकं पावमानी स्वस्य दीनी स्वदोहाहि वयस्वती ऋषिभिः सम्भूतो रसः ब्राह्मणेष्वमृतं हितं पावमानीर्दिशन्तु नः इमं लोकमदो आमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृता पावमानी सस्थयनी सुदुर्गाहि कृतश्च्युतः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतं हितं येन देवा पवित्रेण आत्मानां पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मां प्राजापत्यं पवित्रं शतोऽध्यामं हिरण्मयं तेन ब्रह्मविदो नयिं भूतं ब्रह्म पुनीमहे इन्द्रस्सुनैति सगमा पुनादु सोमस्त्वस्या वरुणस्य मीत्यायमो राजा पमृणाभिः पुनातु मां जातवेदामोऽध्ययन्त्या पुनातु तच्छं योरारुणीमहे गातुं यज्ञाय गातुं यज्ञपते देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिघातु भेषजं शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः वरुणाय नमः यदास्तानं प्रतिष्ठापयामि प्राच्यां दिशि देवा ऋतिभ्यो मार्जयन्तां दक्षिणां दिशि वासो पितरः मार्जयन्तां प्रतीच्यां दिशि गृहावशवो मार्जयन्तामुदीच्यां दिश्याप ओषधयो वनस्पतयो मार्जयन्ताम् ऊर्ध्वायं दिशा यज्ञसंवत्सरो यज्ञपतिर्यज्यन्ताय राज्यां वेदेभ्यो ब्राह्मणेभ्यो नानागोत्रेभ्यः नानानामाभ्यः स्वस्ति पुण्यावाचनमन्त्रप्रदीक्षां सम्प्रतते नमः ॐ शान्ति शान्ति शान्तिः।